नमः श्री यतिराजाय विवेकानंद सूरये सच्चित्सुख स्वरूपाय स्वामिने श्री गुरुभ्यो नमः। हरिः ओम। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। नमः श्री शंकरानंद गुरुपादाम्बुजन्मने सविलास महामोह ग्राह ग्रासैक कर्मणे। अस्तु, प्रष्टव्यं किमपि अस्ति वा? अन्ते पृच्छन्ति वा? अन्ते पृच्छामः। अस्तु, अद्य पञ्चदश्यां द्वैतविवेकाख्यं चतुर्थं प्रकरणम्। तत्र टीकायां नत्वा श्री भारतीतीर्थ विद्यारण्यमुनीश्वरौ मया द्वैतविवेकस्य क्रियते पदयोजना इति व्याख्याने विद्यमानः मङ्गलश्लोकः। पञ्चदश्याम् अयं विशेषः एकैकं प्रकरणमपि कश्चन ग्रन्थ इव व्यवह्रियते बहुत्र। यथा तत्त्वविवेकः इति आदिमं प्रकरणमासीत्। तत्त्वविवेकः इत्येव एकः स्वतन्त्रः ग्रन्थः इति रूपेण अन्ये ग्रन्थकाराः अस्य उल्लेखं कुर्वन्ति। यथा अप्पयदीक्षितकृत सिद्धान्तलेशसङ्ग्रहग्रन्थे अनेकत्र पञ्चदशी ग्रन्थे विद्यमानाः विषयाः तत्र तत्र उद्धृताः। तदा तैः किं क्रियते? तत्त्वविवेके एव मुक्तम्, तदुक्तं तत्त्वविवेके इति वा, अथवा नाटकदीपे एव मुक्तम् इत्युच्यते, चित्रदीपे एव मुक्तम् इत्युच्यते। एवञ्च एतानि यद्यपि अस्य ग्रन्थस्य प्रकरणानि, तथापि एवं विधः व्यवहारोऽपि वर्तते। अतः अत्र ग्रन्थस्य व्याख्यानकर्ता सः इदं यत् प्रकरणम् अस्य प्रकरणस्य आरम्भः इत्युक्तौ ग्रन्थस्य आरम्भ इव स्वयमपि मङ्गलाचरणं करोति। नत्वा श्री भारतीतीर्थ विद्यारण्यमुनीश्वरौ इति। तत्र विद्यारण्यमुनीनां गुरवः भवन्ति भारतीतीर्थस्वामिनः। परम्परायाम् इदं भवद्भिः ज्ञायेत। शृङ्गेरी शारदापीठस्य पीठाधिपतयः आसन् विद्यारण्यमुनयः। तेषां गुरवः भवन्ति भारतीतीर्थमहास्वामिनः। एवं तेषामपि गुरवः भवन्ति विद्यातीर्थमहास्वामिनः। अतः विद्यारण्यमुनयः स्वीयग्रन्थे तत्र तत्र भारतीतीर्थानाम् एवं विद्यातीर्थगुरूणाञ्च स्मरणं कुर्वन्ति। अयमपि व्याख्यानकारः अस्य
ग्रन्थस्य कर्तॄन् विद्यारण्यमुनीन् तथैव तेषां गुरून् श्रीभारतीतीर्थान् च नमस्करोति। तथा नमस्कारं कृत्वा चिकीर्षतस्य ग्रन्थस्य निष्प्रत्यूह परिपूरणाय अभिलषितदेवतातत्त्वानुस्मरणलक्षणं मङ्गलम् आचरन्। अस्य वेदान्तप्रकरणत्वात् शास्त्रीयमेव अनुबन्धचतुष्टयं सिद्धवत्कृत्य ग्रन्थारम्भं प्रतिजानीते ईश्वरेणापि इति। इदं तु प्रसिद्धं वर्तते। ग्रन्थस्य निर्विघ्नपरिसमाप्तये ग्रन्थकाराः मङ्गलम् आचरन्ति। शिष्यशिक्षायै तत् मङ्गलाचरणं ग्रन्थतो निबध्नन्ति। तच्च मङ्गलं पुनः आशीरूपं, नमस्काररूपं, वस्तुनिर्देशरूपं च इति त्रिविधम्। एवं सति ईश्वररूप देवतातत्त्व स्मरणरूपम् इहं मङ्गलम्। ईश्वरस्य स्मरणं कृतं भवति ईश्वरेणापि इति श्लोकेन। अतः तदेव मङ्गलम्। ग्रन्थारम्भे विषय अनुबन्धचतुष्टयम् अधिकारिसम्बन्धविषयप्रयोजनानि तानि तु प्रसिद्धान्येव सन्ति इति कारणेन अत्र अधिकं विवरणं न क्रियते। साक्षात् विषयस्य आरम्भमेव करोति ग्रन्थकारः। तत्र अस्य प्रकरणस्य नाम वर्तते द्वैतविवेकः। द्वैतस्य विवेकः, विवेकः विवेचनं, द्वैतस्य विवेचनं यः क्रियते। ब्रह्म भिन्नं जगत् सर्वं द्वैतशब्देन उच्यते। तच्च द्वैतम् अर्थात् जगत् यस्मिन् ब्रह्मणि नास्ति तत् अद्वैतम् इत्युच्यते। द्वैतप्रपञ्चे पुनः प्रपञ्चस्य कारणं परमात्मा अथवा ईश्वरः अथवा ब्रह्म इति उपनिषत्सु एवं न्यायादिशास्त्रेषु अपि प्रसिद्धम्। ईश्वरः इदं जगत् सृजति। स एव ईश्वरः अनेकैर्नामभिरुच्यते। ईश्वरः इति वा, परमेश्वरः इति वा, परमात्मा इति, भगवान् इति, अथवा वेदान्तेषु ब्रह्म इति, क्वचित् पुरुषः इति, एवं नाम अनेकानि नामानि सन्ति। तथा च सः ईश्वरः इदं जगत् सृजति। किन्तु अस्मिन् प्रकरणे अयं विशेषः प्रदर्श्यते। जीवोऽपि सृजति, जीवस्यापि स्रष्टृत्वं वर्तते। ईश्वरस्य स्रष्टृत्वम् अस्ति इति इदानीं तत्र अग्रे विचारणीयं वर्तते। किन्तु जीवेनापि किञ्चित् सृष्टं वर्तते। जीवः कथं सृजति, किं सृजति इति तु प्रश्नः अस्त्येव। तत्सर्वं विशदीकर्तुमेव ग्रन्थकारः इदानीं प्रवृत्तः अस्ति। अतः वदति ईश्वरेणापि जीवेन सृष्टं द्वैतं विविच्यते। व्याख्याने ईश्वरेण, ईश्वरो नाम कारणोपाधिकेन अन्तर्यामिणा इति वर्णम्। एवं किमर्थम् उच्यते? ईश्वरः कारणोपाधिः, कारणम् उपाधिः यस्य सः कारणोपाधिः अथवा बहुव्रीहोकप्रत्ययः कारणोपाधिकः। कारणशब्देन अविद्या अथवा माया इत्युच्यते। जीवेश्वरयोः स्वरूपनिरूपणावसरे शास्त्रे प्रकारद्वयम् आश्रियते। तत्र एकः प्रकारः अस्मिन्नेव ग्रन्थे तत्त्वविवेकप्रकरणे आदौ उक्तः। एकस्याः मूलप्रकृतेः रूपद्वयम् अविद्या माया चेति। तत्र सत्त्वशुद्ध्यविशुद्धिभ्यां माया विद्येचते मते इत्युक्तम्। विशुद्धसत्त्वप्रधाना माया, मलिनसत्त्वप्रधाना अविद्या इति विभागं कृत्वा मायोपाधिकः ईश्वरः, अविद्योपाधिकः जीवः। माया ईश्वरस्य उपाधिः, अविद्या जीवस्य उपाधिः इति तत्र विवरणं कृतम्। अन्योऽपि प्रकारः वर्तते।
अविद्या वा माया वा सा एकैव, सा एव ईश्वरस्य उपाधिः। तर्हि जीवस्य उपाधिः कः इति चेत् अन्तःकरणं जीवस्य उपाधिः। अन्तःकरणोपाधिकं चैतन्यं जीवः इति अयम् अन्यः प्रकारः। तत्र अविद्या अथवा माया, अविद्यात्मिका माया, सा कारणशब्देन उच्यते, यतः तस्याः उत्पत्तिर्नास्ति। सर्वमन्यत् तया सृज्यते, सा तु नैव सृज्यते, अन्यस्य सर्वस्यापि कारणम्। अनन्तरम् अन्तःकरणम् इति यदुच्यते तत्तु उत्पद्यते। यथा मुण्डकोपनिषदि एवं श्रुतिः प्रसिद्धा वर्तते, एतस्मात् जायते प्राणो मनः सर्वेन्द्रियाणि च। तत्र एतस्मात् अक्षरात् परमात्मनः एतस्मात् जायते, किं जायते? प्राणः जायते, मनः जायते, इन्द्रियाणि जायन्ते इत्येवम्। एवञ्च मनः अथवा अन्तःकरणम् इति इदं जायते, उत्पद्यते, तस्मात् कार्यशब्देन अस्य व्यवहारः। तथा च मायोपाधिकः ईश्वरः कारणोपाधिकः, अन्तःकरणोपाधिकः जीवः कार्योपाधिकः। अतः व्याख्यानकाराः ईश्वरेणापि जीवेन इत्यत्र ईश्वरेण इति शब्दस्य अर्थं वर्णयन्ति। कारणोपाधिकेन अन्तर्यामिना, सर्वत्रापि अस्मिन् जगति अन्तर्यामि ब्राह्मणोक्तरीत्या बृहदारण्यके 3 अध्याये तत्र यः पृथिव्यां तिष्ठन्, योऽप्सु तिष्ठन्, यस्तेजसि तिष्ठन् इत्येवम् अनेकेषु भूतेषु इन्द्रियेषु बहुत्र परमात्मा अन्तर्यामिरूपेण विद्यते इति निरूपितम्। अतः अन्तर्यामी सः ईश्वरः, सः स्रष्टा, पुनश्च जीवेनापि सृष्टं, जीवेन कार्योपाधिकेन, कार्यम् उपाधिः यस्य सः कार्योपाधिकः, अहं प्रत्ययिना च, जीवेन अपि इति शब्दः अस्ति, जीवेन च इत्यर्थः। ईश्वरेण जीवेन अपि, ईश्वरेण जीवेन च इत्यन्वयः। कार्योपाधिकेन जीवेन तस्य वर्णम् अहं प्रत्ययिना, अहम् इति प्रत्ययः यस्य जायते सः अहं प्रत्ययी जीवः। अहम् अहमिति सर्वेषामपि अहमाकारकः अनुभवः जायते इति तु प्रसिद्धमेव। अत एव क्वचित् आक्षेपः क्रियते, अहम् अनुभवविषयत्वेन आत्मा लोके सिद्ध एव वर्तते खलु, किं शास्त्रेण उपदेष्टव्यम् इति। किन्तु तत्र समाधानं भवति, अहम् इत्यनुभवस्य सर्वस्यापि सत्त्वात् कश्चित् वर्तते आत्मा इत्येतावद् ज्ञायते, तस्य स्वरूपं तु न ज्ञायते। अत एव चार्वाकाः सः देह एव इति वदन्ति, इन्द्रियाणि इति वदन्ति, एवम् अन्ये स्वस्वमतरीत्या वदन्ति। तर्हि उपनिषद्रीत्या तस्य स्वरूपं निश्चेतव्यम् इति कृत्वा एव सूत्रकारः अथातो ब्रह्मजिज्ञासा इति सूत्रम् आरेभे इति तस्य आक्षेपस्य समाधानम्। एवञ्च अहं प्रत्ययी जीवः, ताभ्यां सृष्टम् उत्पादितं द्वैतम् इत्यस्य जगत् विविच्यते, विभज्य प्रदर्श्यते। किम् ईश्वरेण सृष्टं, किं जीवेन सृष्टम् इति विभज्य प्रदर्श्यते अस्मिन् प्रकरणे। अस्य द्वैतविवेचनस्य काकदन्तापरीक्षावत् निष्प्रयोजनत्वं वारयति विवेक इति। उत्तरार्धस्य अवतरणिकां कुर्वन्ति, विवेके सति जीवेन हेयो बन्धस्फुटी भवेत्। यः द्वैतविवेकः इदानीम् आरभ्यमाणः वर्तते, अयं सार्थकः, सप्रयोजनः। काकदन्तापरीक्षावत् न निष्प्रयोजनः। काकस्य गतिदन्ताः इति परीक्षणं व्यर्थम्। निष्प्रयोजनं यत् कर्म क्रियते तत्र अयं दृष्टान्ततया उच्यते।
काकस्य कति दन्ताः इति परीक्षणेन किं प्रयोजनं? किमपि प्रयोजनं नास्ति। अत एव कस्य जिज्ञासा कर्तव्या इति चेत् यस्य सन्देहो वर्तते, यस्मिन् विषये सन्देहो वर्तते, पुनश्च यस्य ज्ञानं सप्रयोजनं तत् विचारणीयम्। एतद् विपरीततया यस्य सन्देहो नास्ति, यस्मिन् विषये सन्देहो नास्ति, अथवा तस्य ज्ञानेन प्रयोजनमपि नास्ति, तत् न विचारणीयम्। यदसन्दिग्धम् अप्रयोजनं न तत् प्रेक्षावत् प्रतिपित्सा गोचरः इति इममेव अर्थं भामतीकारः वदन्ति। प्रकृते च अयं द्वैतविवेकः नैव निष्प्रयोजनः, प्रयोजनम् अस्ति। किं तत्? विवेके सति जीवेश्वरसृष्टयोः द्वैतयोः विवेचने कृते सति अग्रे किं? जीवेन हेयः बन्धः स्फुटीभवेत्। जीवेन पूर्वोक्तेन, जीवस्य निरूपणं पूर्वं कृतम्, अन्तःकरणोपाधिकः जीवः, तस्य तेन हेयः, हेयः इत्युक्तौ परित्याज्यः, ओहात्यागे इति धातुः, हेयः त्याज्यः। जीवेन बन्धः त्याज्यः। कुतः? कोऽपि बन्धं नेच्छति, बन्धात् मोक्षम् इच्छति। इच्छामात्रेण कथं सिद्ध्यति? बन्धः त्यक्तव्यश्चेत् कथं त्यक्तव्यः इति विचारणीयम्। अतः परित्याज्यः बन्धोऽपि ज्ञातव्यः, तत्र हेतुरपि ज्ञातव्यः। बन्धस्य, बन्धः इत्युक्तौ केवलं बन्धस्य ज्ञानमिति न, बन्धः कथम् आगतः। यथा रोगः त्यक्तव्यः, रोगः निवर्तनीयः, किं कर्तव्यं? तस्य रोगस्य कारणं किम् इति ज्ञातव्यम्। तस्मात् बन्धः त्यक्तव्यः, बन्धः ज्ञातव्यः इत्युक्तौ बन्धस्य हेतुः ज्ञातव्यः। कथम् एषः आगतः, एषः बन्धः कथम् आगतः, बन्धस्य कारणं किम्? अत एव योगशास्त्रे किं क्रियते? अंशचतुष्टयं निरूप्यते। हेयं हानं, हानोपायः हेयहेतुः, हेयं हेयहेतुः, हानं हानोपायः इति तत्र उच्यते। तत्र हेयं दुःखमनागतम्। इदानीम् अनुभूयमानं दुःखं तु अनुभूयमानमेव वर्तते प्रारब्धकर्मवशात्, अत्र किमपि कर्तुम् अशक्यम्। इतः परं यद् दुःखम् आयाति तत्तु दुःखं हेयम्। तद् दुःखं कथम् आगतं? हेयहेतुः। तत्र तदीयशास्त्ररीत्या प्रकृतिपुरुषसंयोगः इति तैरुच्यते। अतः ते तत्सर्वं निरूपयन्ति। किं हेयं, हेयहेतुः कः इति। तद्वदत्रापि हेयहेतुः कः, बन्धः कथम् आगतः इत्येतत् स्फुटीभवेत्, स्पष्टतां गच्छेत्, स्पष्टतां गच्छति। अर्थात् एतावत् जीवेन हेयम् इति निश्चीयते इत्यर्थः। जीवेन किं हातव्यं वर्तते, किं त्यक्तव्यम् इत्येतत् निश्चेतव्यम्। तथा निश्चये सति खलु त्यागः कर्तुं शक्यते। यथा वयमपि एतावदस्मदीयं रक्षणीयम् इति क्वचित् विषये चिन्तयामः, अन्येषु वस्तुषु एतत् त्याज्यम् इति चिन्तयामः। तथा च स्वस्वरूपभूतं हेयम् उपादेयम् अन्यत् त्याज्यम्। अत एव न्यायशास्त्रेऽपि तत्र द्वादशविधं प्रमेयम् इति निरूप्य आत्मा अपवर्गः इत्येतद्वयम् उपादेयम्, अन्यत् सर्वं हेयम् इति वदन्ति। अस्तु, एतावता विवेकः कर्तव्यः सप्रयोजनः इत्युक्तम्। अग्रे ईश्वरस्य जगत्कारणत्वम् वक्तव्यम्। ईश्वरेण किं सृष्टमिति। तत्र एकः प्रश्नः भवति, ननु अदृष्टद्वारा जीवानामेव जगद्धेतुत्वं वादिनो वर्णयन्ति, अतः कथम् ईश्वरस्रष्टृत्वम् उच्यते जगतः इत्याशङ्क्य। अयमर्थः, सर्वे दार्शनिकप्रपञ्चे सर्वे दार्शनिकाः ईश्वरं नाङ्गीकुर्वन्ति। आस्तिकदर्शनेष्वपि
सर्वत्र ईश्वरस्य अङ्गीकारः नास्ति, यथा सांख्यदर्शने यथा वा मीमांसादर्शने। एवं सति ईश्वरः जगत्कारणमिति तु अङ्गीकर्तुं न शक्यते इति काचिदाशङ्का। ईश्वरः जगत्कारणमिति न स्यात् तर्हि आस्तिकदर्शनेष्वपि अस्य जगतः सृष्टिः कथं जाता? किं निष्कारणम् इदं जगत्? निष्कारणा सृष्टिर्भवति वा इति चेत् तथा न। जीवाः एव अत्र कारणीभूताः। जीवाः कथं कारणीभूताः? जीवास्तु सृष्टेः अनन्तरं खलु उत्पद्यन्ते। तर्हि सृष्टेन अनन्तरम् उत्पद्यमानाः जीवाः कथं सृष्टिं प्रति कारणभावं भजन्ते इति चेत् तथा न। जीवाः स्वरूपतः नोत्पद्यन्ते। तर्हि किम् उत्पद्यते? जीवस्य शरीरम् उत्पद्यते। एवञ्च शरीरम् उत्पद्यतां नाम, किन्तु शरीरस्य उत्पत्तेः पूर्वमपि जीवाः सन्ति। ते च जीवाः पूर्वं पूर्वस्मिन् शरीरे अन्यस्मिन् शरीरे अन्यत् कर्म कृतवन्तः। न केवलं पूर्वस्मिन् जन्मनि, अनेकेषु जन्मसु अनेकविधं कर्म तैः कृतमस्ति। तच्च कर्म अदृष्टरूपेण इदानीमपि स्थितं। कर्म नाशेपि अदृष्टं तु तथैव तिष्ठति। अतः पूर्वं दोषद्वयं खलु उक्तं, कृतप्रणाशः अनन्तरम् अकृताभ्यागमः इति दोषद्वयं न भवेदिति। तर्हि कृतस्य कर्मणः भोगं विना नाशो नास्ति। पूर्वजन्मसु कृतं यत् कर्म तत् इदानीमपि प्रतीक्षमाणं वर्तते फलं दातुम्। अतः कर्मफलप्राप्तये पुनरेव सृष्टिर्भवेदेव। तथा च जीवकृत कर्म तदेव प्रकृते अदृष्टं, तददृष्टं जगत्कारणम्। अदृष्टद्वारा जीवाः कारणत्वं भजन्ते। अदृष्टद्वारा स्वतः कारणत्वं न सम्भवति। अत एव क्वचित् ईश्वरस्य कारणत्वनिरूपणावसरे अदृष्ट अद्वारकत्वम् उच्यते। अदृष्टद्वारा तु जीवाः अपि कारणं भवन्ति, ईश्वरस्तु न तथा। तस्य तु पुण्यं वा पापं वा नास्ति। अन्यत्र धर्मात् अन्यत्राधर्मात् इति श्रुतेः। तथा च जीवाः एव जगत्कारणीभूताः किमत्र ईश्वरेण इति काचित् शङ्का स्यात्। अतः इमाम् आशङ्कां निराकर्तुं वदति, बहुश्रुतिविरोधात् नेदं चोद्यम् उत्थापयितुम् अर्हति। बह्वीषु श्रुतिषु ईश्वरस्य कारणत्वं श्रुतम्, अतः अयम् आक्षेपः नैव युक्तः इत्यभिप्रेत्य ताः श्रुतीः क्रमेण दर्शयति ग्रन्थकारः। प्रथमतः श्वेताश्वतरवाक्यं तावत् अर्थतः पठति। श्रुतौ यः अर्थः उक्तः तमेव अर्थं व्यञ्जयितुं तद्गतानेव शब्दान् आदाय ग्रन्थकारः अत्र श्लोकं रचयति। प्रायः तत्र विद्यमानमेव पदम्, अर्थोऽपि स एव, किन्तु निबन्धनं तु श्लोकरूपेण। प्रथमतः श्वेताश्वतरोपनिषदि ईश्वरस्य यत् जगत्कारणत्वम् उक्तं तदुच्यते। मायान्तु प्रकृतिं विद्यात् मायिनन्तु महेश्वरम् स मानी सृजतीत्याहुः श्वेताश्वतरशाखिनः। अत्र श्रुतिद्वयं ग्रन्थकारः दर्शयति। प्रथमतः मायान्तु प्रकृतिं विद्यात् मायिनन्तु महेश्वरम् इति वर्तते। अस्य कोऽर्थः? मायोपाधिकं चैतन्यम् ईश्वरः। तत्र माया प्रकृतिः इत्युच्यते। प्रकृतिशब्दस्य कोऽर्थः? चिदानन्दमय ब्रह्म प्रतिबिम्ब समन्विता तमोरजस्तत्त्वगुणा प्रकृतिर्द्विविधा च सा इति आदौ उक्तम्। त्रिगुणात्मिका माया एव प्रकृतिः इत्युच्यते, शक्तिः इत्युच्यते। यद्यपि प्रकृतिशब्दः
सांख्यशास्त्रे स्वतन्त्रे प्रधाने प्रयुज्यते। तत्र प्रकृतिः इति पदं मूलप्रकृतिः इति वा प्रधानम् इति वा शब्दः वर्तते। ते वदन्ति सांख्याः इदं प्रधानम् अथवा एषा प्रकृतिः स्वातन्त्र्येण, तत्र ईश्वरः जीवः कोऽपि चेतनः नापेक्षितः, स्वयमेव स्वातन्त्र्येण इदं जगत् सृजति इति वदन्ति। किन्तु वेदान्तरीत्या प्रकृतिर्नाम माया, मायायाः स्वरूपं यत् सांख्यानां प्रकृतेः स्वरूपं तेन समानं वर्तते, किन्तु महद्वैलक्षण्यम् एतत् यत् एषा माया ईश्वराधीना, माया बिम्बो वशीकृत्य तां स्यात् सर्वज्ञ ईश्वरः इत्युक्तम्। माया ईश्वरस्य अधीने वर्तते, तथा च ईश्वरसापेक्षा माया जगत्कारणं न तु स्वतन्त्रा। ईश्वरः मायया जगत् सृजति, तस्मात् अत्र स्वातन्त्र्यं नास्ति, किन्तु कारणत्वं तु मायायाः वर्तते। तत्रापि ब्रह्म खलु जगत्कारणं भवति, अत्र माया किं कुर्यात्? अतः प्रसिद्धम् इदं वर्तते ब्रह्म जगत्कारणम्। अत एव सूत्रे अर्थात् ब्रह्मसूत्रं जन्माद्यस्य यतः इति ब्रह्मणः जगत्कारणत्वम् उच्यते, माया कथं कारणं स्यात् इति चेत् तत्रोच्यते वेदान्तेषु कारणत्वं द्वेधा निरूप्यते। एकं तु ये स्थूलबुद्धयः वेदान्तप्रतिपाद्यम् अर्थं तथा झटिति ज्ञातुं न शक्नुवन्ति, तेषां कृते कश्चन वादः। ये तु वेदान्तोक्तम् अर्थं ज्ञातुं शक्नुवन्ति, तावता ते ज्ञानिनः सम्पन्नाः मुक्ताः इति न, किन्तु पूर्वं ये उक्ताः स्थूलबुद्धया तदपेक्षया एते उत्तमाधिकारिणः इत्युच्यन्ते। अतः अयं द्वितीयः वादः। प्रथमः परिणामवादः, द्वितीयः विवर्तवादः। कः भेदः परिणामः विवर्तः अनयोः इति चेत् तत्र अनेकधा अनयोः अन्तरं प्रदर्श्यते विवर्तपरिणामयोः। वेदान्तसारे संक्षेपशारीरकश्लोकमेकम् उद्धृत्य अयं विवेकः प्रदर्शितः। तत्र सतत्वतोऽन्यथा प्रथा परिणामः, अतत्वतोऽन्यथा प्रथा विवर्तः इत्युक्तम्। विवर्तो वा परिणामो वा कस्यचित् कारणस्य अवस्थान्तरम्। एकं कारणं पूर्वम् अन्यस्याम् अवस्थायाम् आसीत्, तदेव अवस्थान्तरं प्राप्नोति। यथा मृत् पूर्वं घटरूप अवस्थायां नासीत्, सा मृत् घट अवस्थां प्राप्नोति, मृदेव घटः। योऽयं मृदः घटरूपेण अन्यथा भावः, इदमेव कार्यं वस्तुगत्या तत् कारणम् अवस्थान्तरं प्राप्नोति चेत्, अन्यथात्वं प्राप्नोति चेत् वस्तुगत्या, यथा मृद् वस्तुगत्या एव घटरूपं प्राप्नोति, तदा तस्य कार्यस्य परिणामः इति नाम। तात्विकः अन्यथा भावः, कारणस्य तात्विकः अन्यथा भावः परिणामः। एतद्विपरीततया वस्तुगत्या कारणं कार्यरूपं न प्राप्नोति, किन्तु कार्यात्मना प्रतीयते केवलम्। कारणं तु तथैव तिष्ठति पूर्वदेव, न कोऽपि विकारः जायते, किन्तु कार्यात्मना प्रतीतिविषयो भवति। तत् कार्यं विवर्तः इत्युच्यते। अतात्विकः अन्यथा भावः, तात्विकः अन्यथा भावः परिणामः, अतात्विकः अन्यथा भावः विवर्तः इत्यनयोः विवर्तपरिणामयोर्विवेकः। सत्येवं माया ब्रह्म अनयोर्मध्ये माया जगदाकारेण परिणमते। माया परिणामरूपम् इदं जगत्, माया परिणाम्यपादानम् इत्युच्यते।
ब्रह्म जगतः विवर्तोपादान, यतः जगत् ब्रह्मणो विवर्तः। ब्रह्म वस्तुगत्या जगद्रूपं न प्राप्नोति, ब्रह्म ब्रह्मरूपेणैव तिष्ठति, तथापि तत्र जगत् प्रतीति विषयो भवति, जगद्रूपेण ब्रह्म प्रतीति विषयो भवति। अतः अयं न वस्तुगत्या अन्यथा भावः ब्रह्मणः, तस्मात् विवर्तः। अयं प्रपञ्चः ब्रह्मणः विवर्तः मायायाः परिणामः। अत एव इदानीं द्वयोरपि कारणत्वं युज्यते माया ब्रह्मणो। माया जगदाकारेण परिणमते खलु, तस्मात् माया परिणाम्युपादानम्। ब्रह्म जगदाकारेण विवर्तते, अतः ब्रह्म विवर्तोपादानम् इति द्वयोरपि कारणत्वश्रवणं युज्यते। एवं सति मायां तु प्रकृतिं विद्यादित्युक्तौ माया प्रपञ्चस्य परिणाम्युपादानम् इत्यस्मिन् अर्थे एषा श्रुतिः ग्राह्या। तत्र प्रकृतिः इति शब्दः प्रयुज्यते। उपादानकारणम् इति यद्वयं वदामः, उपादानकारणम् इति इममेव अर्थं वक्तुं श्रुतौ प्रकृतिशब्दः प्रयुज्यते। माया जगतः प्रकृतिः, मायिनं तु महेश्वरं। किं स्वातन्त्र्येण इयं माया जगत् सृजति नेत्याह मायिनं तु महेश्वरं, स्वातन्त्र्यं नास्ति। इदमिदानीं तदुक्तम्। किन्तु महेश्वरः परमात्मा एव मायया जगत् सृजति, सः मायी भवति। माया यस्य वर्तते परमात्मनः, सः परमात्मा अथवा महेश्वरः मायी इत्युच्यते। तथा अत्र पूर्वार्धम् उक्तम् एतावता। मायान्तु प्रकृतिं विद्यान् मायिनन्तु महेश्वरं, तस्यावयवभूतेस्तु व्याप्तं सर्वमिदं जगत् इति अग्रे वर्तते। तदस्माकं प्रकृते अनपेक्षितम्। एवञ्च इयं श्रुतिः मायिनः मायोपाधिकस्य ब्रह्मणः अथवा ईश्वरस्य जगत्कारणत्वं दर्शयति। तत्रैव श्वेताश्वतरोपनिषदि अपरश्रुतिः अर्थात् अपरं वाक्यं स मायी सृजति इत्याहुः। तत्र पूर्णं वाक्यं तु अस्मान् मायी सृजति विश्वमेतत् इति वर्तते। अस्मात् जगत् उत्पद्यते इति शेषः पूर्णीया भवति। कथं परमात्मा उत्पादयति? मायी सृजति, मायी मायोपाधिकः ईश्वरः जगत् सृजति इति। अस्मान् मायी सृजति विश्वमेतत् तस्मिश्चान्यो मायया संनिरुद्धः इति अग्रे जीवस्य विषये उच्यते। अस्मान् मायी सृजति इति न, अस्मान् मायी सृजते विश्वमेतत्। तथा च वाक्यद्वयमादाय ईश्वरस्य जगत्कारणत्वं यत् श्वेताश्वतरोपनिषदि दर्शितं तद् ग्रन्थकारेण उद्धृतम्। एवं इतः परम् अनेकेषु श्लोकेषु अनेकाः श्रुतयः उद्ध्रियन्ते अस्मिन्नेव अर्थे, ब्रह्म जगत्कारणम्। ऐतरेयोपनिषद्वाक्यम् अर्थतः अनुसंक्रामति आत्मा वा इदमग्रे भूत् स ईक्षत सृजा इति संकल्पे नासृजल् लोकान् स एतान् इति बहुऋचा। ऐतरेयोपनिषदि एवं वर्तते। तत्र आदावेव उपनिषदः आरम्भः एवं भवति, आत्मा वा इदमेक एवाग्र आसीत् नान्यत् किञ्चन विशत् स ईक्षत लोकान् सृजा इति स इमान् लोकान् सृजत इति वर्तते। अर्थः स्फुटः एव वर्तते। व्याख्यानेपि सा श्रुतिः दर्शिता। आत्मा वा इदमेक एवाग्र आसीत्, सृष्टेः पूर्वं केवलम् आत्मैव आसीत्। यथा सदैव सौम्येदमग्र आसीत् इति पूर्वमेकवारम् उक्तम्, अग्रे पुनरायाति। स एव अर्थः। सृष्टेः पूर्वम् आत्मानं परमात्मानम् ईश्वरं विहाय इदं भूतभौतिकात्मकं जगत् नासीत्। नान्यत् किञ्चन विशत्,
मिषत् तत्र चलनयुक्तं किमपि नासीत्। तथा सति तस्य ईश्वरस्य एवम् इच्छा सञ्जाता लोकान्नुसृजा इति। अहम् इमान् लोकान् सृजामि, लोकाः मया सृष्टव्याः इति तस्य मनसि सङ्कल्पः उत्पन्नः। स इमान् लोकान् असृजत, सः ईश्वरः इमान् लोकान् असृजत, सृष्टवान्। अस्यां श्रुतौ ईश्वरस्य जगत्कारणत्वं स्फुटम् उक्तं वर्तते। अत्र इदमपि ज्ञातव्यं, ब्रह्मणः अथवा ईश्वरादिदं जगत् सृज्यते इत्युक्तौ ईश्वरः अथवा ब्रह्म कारणं, कारणम् इत्युक्तौ कीदृशं कारणत्वम् इति तत्र पुनर्जिज्ञासा जायेत। यतः एवं हि नैयायिकाः वदन्ति, त्रिविधं कारणं समवायि असमवायि निमित्तभेदात् यत् समवेतं कार्यम् उत्पद्यते तत् समवायि कारणम् इत्येवं तेषां कारणभेदानां लक्षणम् उक्तम्, उदाहरणञ्च उक्तं। यथा कपाले समवायसम्बन्धेन घटः उत्पद्यते, अतः घटं प्रति कपालः समवायिकारणम् इति वदन्ति। अनन्तरं कार्ये कारणे वा समवेतं सत् यत् कारणं भवति, यथा असमवायिकारणं, तत्र कपालद्वयसंयोगः घटं प्रति कारणं। कीदृशं तत् कारणम् इत्युक्तौ असमवायिकारणम् इति वदन्ति। एतदुभयभिन्नं यत् कारणं तत् निमित्तकारणं, यथा घटं प्रति दण्डः चक्रम् इत्यादिकम्। वेदान्ते तु एवं कारणनिरूपणं न क्रियते, किन्तु कारणं तु द्विविधमेव। तच्च उपादानं निमित्तं चेति, तदपि लोकप्रसिद्धिमाश्रित्य। यतः सिद्धान्ते एवंविधः भेदोऽपि न भवति। लोकरीत्या उच्यते एकं कार्यम् उत्पद्यते चेत् तत्र एकम् उपादानकारणम् अपरञ्च निमित्तकारणम्। तर्हि कुत्र गतं समवायिकारणम् असमवायिकारणम्? असमवायिकारणमिति नास्त्येव। यद्भवन्तः असमवायिकारणम् इति वदन्ति तत् निमित्तकारणमेव। समवायिकारणं समवायस्य अनङ्गीकारात्। तत्र समवायिकारणम् इति पदं न प्रयोक्तव्यम्। समवायः इति अयं पदार्थः केवलं नैयायिकैरेव प्रदर्शितः, निरूपितश्च। तत्र इतरेषां दार्शनिकानाम् अङ्गीकारो नास्ति। वेदान्ते तु सुतरां समवायः नाङ्गीक्रियते। तर्हि समवायिकारणम् इति किमपि कारणं न भवति वा कार्यस्य इति चेत् उपादानकारणम् इति तत्र व्यवहारः। यत् नैयायिकाः यस्मिन् अर्थे समवायिकारणम् इति पदं प्रयुञ्जते तत्र उपादानकारणं प्रकृतिः इति अस्माभिः उच्यते। एवञ्च घटं प्रति मृत् उपादानकारणं, पटं प्रति तन्तवः उपादानकारणम्, अन्यद् भवति निमित्तकारणं। यथा मृत् उपादानकारणं भवति चेत् तद्भिन्नं, कुलालः चक्रं दण्डः अन्यद् यत्किञ्चित् तत् सर्वमपि निमित्तकारणम्। किन्तु वेदान्ते अयं विशेषः। मया इदमिदानीम् एतदुक्तं, प्रपञ्चः यदा सृज्यते तदा किञ्चिदुपादानकारणं किञ्चिन्निमित्तकारणम् इति द्विविधं कारणं नास्ति। एकमेव कारणम् उपादानं, तदेव निमित्तमपि। यतः मृत् घटस्य कारणम् इत्युक्तौ कोऽर्थः? मृदेव घटरूपेण तिष्ठति, मृदेव घटभावम् आप्नोति। एवं सर्वमपि कारणं तथैव। किन्तु तत् यदा कारणं कार्यभावं प्राप्नोति तदा स्वयमेव न कार्यत्वं प्राप्नोति, अन्यः कश्चित् अपेक्षितः। यथा कुलालः, कुलाले सति सा मृत् घटरूपं प्राप्नोति। अतः यदुपादानकारणं तस्मात् भिन्नं किञ्चित् कारणम् अपेक्षते तत्र। किन्तु
यदा ब्रह्म जगद्रूपत्वं प्राप्नोति, ब्रह्म जगद्भवति, विवर्तोपादानम् इत्येव भवतु नाम। यदा ब्रह्म जगद्रूपं प्राप्नोति तदा अन्यः कश्चिदागत्य इदं ब्रह्म जगद्रूपेण परिणमयति अथवा अन्यथा करोति इति न। यथा मृदपेक्षया अन्यः कुलालः मृदं घटरूपेण परिणमयति तथा अत्र न। यद् ब्रह्म जगतः उपादानकारणं तत् अन्यनिरपेक्षं सत् स्वयमेव कार्यरूपं प्राप्नोति, निमित्तमन्यत् नास्ति। अत एव ब्रह्म जगतः अभिन्ननिमित्तोपादानकारणम् इत्युच्यते। यतः इदं पुनः अत्र किमर्थमुक्तम् इत्युक्तौ याः श्रुतयः अत्र प्रदर्श्यन्ते तत्र उपादानत्वं क्वचित् स्फुटं वर्तते, क्वचित् निमित्तकारणत्वम्। एतावता गतिसामान्यादिति न्यायेन सर्वासामपि उपनिषदां समानः अर्थः। अतः यत्र स्फुटतया एकविधं कारणत्वम् ईश्वरस्य उक्तं तत्रापि द्विविधं कारणत्वमपि तस्यैव इति ज्ञातव्यम्। एवञ्च सति ऐतरेयोपनिषदि इदं वाक्यं श्रुतं, तच्च ग्रन्थकारेण इदानीम् उद्धृतं। परमात्मा इमान् लोकान् सृजत सृष्टवान् इति। अद्वितीयस्य, अत एव पदम् अद्वितीयस्य, अद्वितीयः परमात्मा एव आसीत्। तस्य जगत्सृष्टत्वं बहुऋचाः, बहुऋचा इत्युक्तौ ऋक्शाखाध्यायिनः, ऋक्शाखाध्यायिनां बहुऋच इति संज्ञा। बहुऋचाः एवम् आहुः, ऋक्शाखा अध्येतारः एवम् आहुः। अतः ऐतरेयोपनिषत् ऋग्वेदीया उपनिषद् वर्तते। अग्रे तैत्तिरीयश्रुतिम् उद्धरति ग्रन्थकारः। खं वायुवग्निजलोर्व्योषध्यन्नदेहाः क्रमादनी सम्भूता ब्रह्मणस्तस्मादेतस्मादात्मनोऽखिलाः। अत्र तैत्तिरीयोपनिषदः वाक्यम् अर्थतः निबद्धम्। एवमस्ति तद्वाक्यम्। पञ्चकोशनिरूपणावसरे किञ्चिदुक्तमासीत्। ब्रह्मविदाप्नोति परम् इत्युक्त्वा गुहाः उक्ताः। यो वेद निहितं गुहायां परमे व्योमन् इत्यारभ्य। तत्र यो वेद निहितं गुहायां परमे व्योमन् सोष्णुते सर्वान् कामान् सः ब्रह्मणा विपश्चिता इति इत्युक्त्वा अग्रे तस्मादेव ब्रह्मणः जगत्सृष्टिः कथं जायते इत्येतत् निरूपितम्। जगत्सृष्टिः कुतः निरूपणीया इत्यपि तत्र प्रश्नः स्यात्। यतः ब्रह्मविदाप्नोति परम् इत्युक्तं, सत्यं ज्ञानम् अनन्तं ब्रह्म इति तस्य स्वरूपमपि उक्तं। तर्हि तस्य ब्रह्मणः ज्ञानेन परं मोक्षं प्राप्नोति। अत्र जगतः प्रसक्तिः कथम् इति चेत् तत्रोच्यते सत्यं ज्ञानम् अनन्तं ब्रह्म इत्युक्तम्। अनन्तपदेन देशतः कालतः वस्तुतश्चेति त्रिविधाः अन्ताः परिच्छेदाः व्यावर्त्यन्ते। देशतः परिच्छेदो नास्ति व्यापित्वात्, कालतः परिच्छेदो नास्ति नित्यत्वात्, वस्तुतः परिच्छेदो नास्ति सार्वात्म्यात् इत्युक्तम्। सर्वस्यापि कार्यस्य ब्रह्मैव आत्मा। तथा च वस्तुतः परिच्छेदो नास्ति सर्वमपि ब्रह्मैव सर्वस्यापि कारणत्वात्। कथं कारणत्वम् इत्याकाङ्क्षायाम् अग्रे तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः इति ग्रन्थः आरभ्यते। तथा च ब्रह्मणः वस्तुतः परिच्छेद निवृत्त्यर्थं यत् जगत्कारणत्वं ब्रह्मणि वर्तते तस्य जगत्कारणत्वस्य निरूपणाय अग्रिमः ग्रन्थः। तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः। तस्मादेतस्मात् इति तत्र पदद्वयं। यतः
तत्र मन्त्रवर्णे सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्रापि ब्रह्म श्रुतमस्ति। ब्रह्मविदाप्नोति परम् इत्यत्रापि ब्रह्मपदं वर्तते। तयोरुभयोः परामर्शार्थं तस्मादेतस्माद् इत्युक्तम्। तस्माद्वा एतस्मादात्मनः आकाशः सम्भूतः इत्यारम्भः। प्रसिद्धा वर्तते इयं श्रुतिः, यतः अत्र क्रमेण पञ्चभूतानां सृष्टिरुक्ता। आत्मन आकाशः सम्भूतः, आकाशाद्वायुः सम्भूतपदम् अनुवर्तते। आकाशाद्वायुः इत्युक्तौ आकाशाद्वायुः सम्भूतः उत्पन्नः। अग्रे वायोरग्निः, अवायोरग्निः उत्पन्नः, अग्निरापः, अद्भ्यः पृथिवी, पृथिव्या ओषधयः, ओषधीभ्यो अन्नम्, अन्नात् पुरुषः इत्यपि अग्रे वर्तते। पञ्चभूतानां सृष्टेः परम् अनन्तरं पृथिव्या ओषधयः व्रीह्यवाद्याः उत्पद्यन्ते। अनन्तरम् ओषधीभ्यः अन्नम् अद्यते इति अन्नम् उत्पद्यते। पुरुषाः तत् अन्नं भक्षयन्ति। तेन अग्रे अन्नात् पुरुषः, भक्षितमेव अन्नं तत् शुक्रशोणितादि परिणामं प्राप्य अग्रे देहान्तरस्य कारणं भवति इति अर्थं मनसि निधाय अन्नात् पुरुषः इत्यपि तत्र उक्तम्। इमम् अर्थं प्रकृते ग्रन्थकारः सङ्गृह्णाति। खं वायुवग्नि, अत्र क्रमः एवमेव वक्तव्यः। यदा पञ्चभूतानां सृष्टिरुच्यते अयमेव क्रमः। आदौ आकाशः, अनन्तरं वायुः, अग्निः, आपः, पृथिवी। अत्र अस्माकं स्वातन्त्र्यं नास्ति। यथेष्टं वयं क्रमे परिवर्तनं कर्तुं न शक्नुमः। तस्मात् पूर्वमपि ग्रन्थकारः प्रथमप्रकरणे यदा पञ्चभूतानां सृष्टिं वदति तदानीं कथम् उक्तवान्? तत्र वियत् पवन तेजोम्बु भुवो भूतानि जज्ञिरे इत्याह। वियत् पवन तेजोम्बु भुवः, वियत् आकाशः, पवनः वायुः, वियत् पवन तेजोम्बु भुवः, तेजः अम्बु आपः, भुवः पृथिवी। अतः अत्रापि खम् आकाशः, वायुवग्निजलोर्व्योषध्यन्न देहाः, वायुश्च अग्निश्च जलञ्च उर्वी च ओषधयश्च अन्नञ्च देहश्च वायुवग्निजलोर्व्योषध्यन्न देहाः इति द्वन्द्वसमासः इति भवन्तः जानन्ति। अयमेव क्रमः। खं वायुः अग्निः जलम् उर्वी इत्युक्तौ पृथिवी, अनन्तरम् ओषधयः अन्नं देहः पुरुषः। तत्र पुरुषः उत्पन्नः इति यद्यपि श्रुतौ श्रूयते, किन्तु पुरुषशब्देन किं ग्राह्यं? किं जीवः ग्राह्यो वा इति चेत् स्वरूपतः जीवस्य उत्पत्तेरभावात् जीवः उत्पद्यते इत्यस्य जीवस्य शरीरम् उत्पद्यते इत्यर्थः। अतः देहाः इत्युक्तम्। क्रमात् अमी क्रमात् सम्भूताः उत्पन्नाः। ब्रह्मणस्तस्मादेतस्मादात्मनोऽखिलाः, अखिलाः प्रागुक्ताः देहाः वायुवादयः उत्पन्नाः इति तैत्तरीय श्रुतिराह। अत्र श्लोके तैत्तरीयश्रुतौ एवमुक्तम् इति अस्मिन् श्लोके नास्ति, यतः इतोपि वक्तव्यं वर्तते। तैत्तरीयोपनिषदि उक्तम् अन्यमपि अर्थम् अग्रे ग्रन्थकारः कथयिष्यति। तस्मात् तैत्तरीयोपनिषदि इति पदं न निविष्टम्। अग्रिमश्लोके वर्तते तत्। व्याख्याने ईश्वरस्य जगत्कारणत्वे तैत्तरीयश्रुतिरपि प्रमाणमित्यभिप्रेत्य तद्वाक्यम् अर्थतः पठति द्वाभ्यां श्लोकाभ्याम् एकः श्लोकः समाप्तः। अग्रे बहुस्याम् अहमेवातः प्रजायेयेति कामतः तपस्तप्त्वा हृदत् सर्वं जगदित्याह तित्तिरिः एवमाह इत्युक्तौ तैत्तरीयोपनिषदि अयमर्थः उक्तः। कः? बहुस्यामहमेवातः,
व्याख्यानं पश्यन्तु। तत्र स्फुटमुक्तं सत्यं ज्ञानमनन्तं ब्रह्म इत्युपक्रम्य तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः इत्यादिना अन्नात् पुरुषः इत्यन्तेन वाक्येन गुहाहितत्वेन प्रत्यगभिन्नात् ब्रह्मणः आकाशादिदेहपर्यन्तं जगदुत्पन्नम् इत्यभिधाय इत्येतावत् पूर्वमेव जातम्। उपरिष्टादपि सोकामयत बहुस्यां प्रजायेय इति सतपोतप्यत सतपस्तप्त्वा इदं सर्वमसृजत यजिदं किञ्च इति वाक्येन तस्यैव ब्रह्मणः जगत्सर्जनेच्छापूर्वकपर्यालोचनेन जगत्सृष्टृत्वं तिर्हि आह इत्यर्थः। तस्माद्वा एतस्मात् इत्यादिना वाक्येन यः अर्थः उक्तः स एव अर्थः तस्याम् उपनिषदि अग्रे आनन्दमय पर्यन्तं निरूपणं कृत्वा असन्नेव स भवति इत्यादि एका श्रुतिः पूर्वम् उदाहृता। ततः परम् इदं वाक्यम् आयाति। तत्र अयं विशेषः सोकामयत बहुस्यां प्रजायेय। सः परमात्मा अकामयत, तस्य एवं विधा इच्छा उत्पन्ना। बहुस्यां प्रजायेय, अत्र अयं विशेषः पूर्वस्मिन् वाक्ये तस्माद्वा एतस्मात् इत्यादि वाक्ये इच्छापूर्वकं परमात्मा जगत् सृजति इत्यर्थः नोक्तः। ब्रह्मणः इदं सर्वम् उत्पन्नम् इत्येतावत् उक्तम्। तत्र इच्छापूर्वकसृष्टृत्वं स्फुटं न विहितम्। अतः अत्र तदुच्यते सः अकामयत, सः अकामयत, यत् ऐतरेयोपनिषदि उक्तमासीत् स ईक्षत लोकान् सृजा इति, तद्वत् सः परमात्मा अकामयत। कथं? कामस्य इच्छायाः आकारः उच्यते बहुस्यां प्रजायेय इति। अहं बहुस्यां, सृष्टेः पूर्वं परमात्मा एक एव आसीत्, अतः तस्य इच्छा उत्पन्ना अहं बहु भवेयम्। एकस्यैव बहुत्वं कथं स्यात् इति चेत् प्रजायेय इति वर्तते। कारणं हि एकं, कार्यस्य कार्याणां वा उत्पत्तेः पूर्वं यदा कार्याणि उत्पद्यन्ते तदा तदेव कारणम् अनेकविधं भावं प्राप्नोति। अतः कार्यकारणयोरभेदः। एवञ्च एकमेव कारणं कार्याणाम् उत्पत्तौ सत्यां बहुत्वं प्राप्नोति। तस्मात् सः परमात्मा अहं प्रजायेय, अहमेव प्रजायेय। अत्र अयमपि विशेषः वर्तते। केवलं सृष्टिं न करोति परमात्मा। यथा कुलालः मृदम् आदाय घटं सृजति तथा परमात्मा न सृजति, किन्तु अहमेव अभिन्ननिमित्तोपादानत्व कारणत्वमिति उक्तम्। अहं स्वयमेव जगद्रूपं प्राप्नोमि, न वस्त्वन्तरम् आदाय जगद्रचयामि, अहमेव जगत् रूपं प्राप्नोमि, प्रजायेय, सृष्टिं करोमि। अहं मामेव प्रपञ्चरूपेण सृजामि। किमर्थम् अन्यत् न स्वीकरोति इति चेत् अन्यत् नास्ति खलु। आत्मा वा इदमेक एवाग्र आसीत्, नान्यत् किञ्चन निमिषत्। तर्हि किम् उपादाय सृजेत् सः? स्वयमेव स्वात्मानं जगद्रूपेण सृजति। तदर्थं सः सतपोतप्यत सतपस्तप्त्वा इदं सर्वम् असृजत। तपः अकरोत्। तपः अकरोत् इत्युक्तौ यथा ऋषयः वनं गत्वा वृक्षस्य अधः उपविश्य तपः कुर्वन्ति अथवा बहुविधं शरीरशोषणं कुर्वन्ति तत्तत् तपस्विनः, तथा शरीरशोषणरूपं तपः अत्र नाभिप्रेतं, किन्तु यस्य ज्ञानमयं तपः इति मुण्डकश्रुत्युक्तरीत्या तस्य ज्ञानमुत्पद्यते खलु, कार्योत्पत्त्यनुकूलं ज्ञानं, तदेव तपः। तथा तपः तप्त्वा इदं सर्वम् असृजत यदिदं किञ्च। यदिदं किञ्च जगति दृश्यते तत्सर्वं सः असृजत, सृष्टवान्, ईश्वरः सृष्टवान् इति वाक्येन तस्यैव ब्रह्मणः जगत्सर्जनेच्छापूर्वकपर्यालोचनेन
जगत्सृष्टृत्वं तित्तिरिः आह इत्यर्थः। इत्याह तित्तिरिः इति श्लोके वर्तते। अग्रे इदमग्रे सदेवासीत् बहुत्वाय तदैक्षत तेजोबन्नाण्डजादीनि ससर्जेति च सामगाः। छान्दोग्योपनिषदः वाक्यम् इदानीम् उदाहरति। छान्दोग्योपनिषदि षष्ठाध्यायः प्रसिद्धः। यतः तत्र यद्यपि अष्टो अध्यायाः भवन्ति, किन्तु छान्दोग्योपनिषदः एवं बृहदारण्यकोपनिषदश्च बृहत्वात् कार्त्स्येन सर्वस्यापि ग्रन्थस्य अध्ययनम् अध्यापनं वा न्यूनं। षष्ठाध्यायस्तु प्रायः सर्वत्र अधीयते अध्याप्यते। ततः तत्र अद्वितीयस्य ब्रह्मणः स्फुटं निरूपणं कृतम्। तत्र एवं श्रूयते इदमग्रे सदेवासीत् सदेव सौम्येदमग्र आसीदेकमेवाद्वितीयम्। पदच्छेदः कथं? सत् एव सौम्य, हे प्रियदर्शन। सौम्य इति पुत्रं प्रति पितुः सम्बोधनं। हे सौम्य, इदम् अग्रे आसीत् एकम् एव अद्वितीयम्। हे सौम्य, इदं यदिदं परिदृश्यमानं जगत् इदम् अग्रे सृष्टेः पूर्वं सदेव आसीत्। सत् ब्रह्म, केवलं ब्रह्मरूपेण आसीत्। तच्च ब्रह्म कीदृशम्? एकमेवाद्वितीयम्। पूर्वं द्वितीयप्रकरणे अत्रत्यानां शब्दानाम् अर्थः वर्णित एव वर्तते। एकम् एव अद्वितीयम् इति पदत्रयं किमर्थम् इति तत्र शङ्कां कृत्वा सजातीय विजातीय स्वगतभेदवारणाय पदत्रयम् इत्युक्तम्। तदिदानीं स्मर्तव्यम्। वृक्षस्य स्वगतो भेदः, पत्रपुष्पफलादितः, वृक्षान्तरात् सजातीयः, विजातीयशिलादितः इत्युक्तम्। एवं ब्रह्मणः अपि उक्त त्रिविधभेदप्रसक्तिर्वर्तते इति कारणेन तेषां भेदानां व्यावर्तये त्रीणि पदानि। हे सौम्य, एकम् एव अद्वितीयम् इदं सत् सृष्टेः पूर्वम् आसीत् इति सद्रूपम् अद्वितीयं ब्रह्म उपक्रम्य अग्रे तत्रैव तदैक्षत बहुस्यां प्रजायेय। तत् सद्रूपं ब्रह्म एवम् आलोचयति, अहं बहुस्यां प्रजायेय। अर्थः स एव। यः अर्थः इदानीं तैत्तिरीय श्रुत्यर्थवर्णनकाले उक्तः स एव। बहुस्यां प्रजायेय इति तत्तेजो सृजत इत्यादिना अग्रे तत् इत्युक्तौ यत् सद्रूपं ब्रह्म। यद्यपि तत्र ब्रह्मपदं नास्ति, किन्तु सत्पदं वर्तते। तत्र पुनः अयं विशेषः ऐक्षत, ईक्षणं करोति इत्यर्थः उक्तः। यत् तत्तत् कार्य सृष्ट्यनुकूलज्ञानम् उत्पद्यते कर्तुः सृष्टिकाले, तदेव ईक्षणम् इत्युच्यते। यथा कुलालस्य घट सृष्टिविषयकम् आलोचनात्मकं ज्ञानम् उत्पद्यते, तद्वत् परमात्मनोऽपि। तत्र सत् इति पदश्रवणेऽपि ब्रह्मपदस्य अभावेऽपि सत्पदेन ब्रह्मैव उच्यते। यतः ब्रह्म चेतनं, चेतनस्यैव इच्छा उत्पत्तुमर्हति। यद्यत्र सांख्यमतोक्तरीत्या सत्पदेन अचेतनं प्रधानं गृह्येत, तर्हि अचेतने इच्छायाः असम्भवात् तस्य ग्रहणम् अनुपपन्नं। तस्मात् अत्र सत्पदेन ब्रह्मैव उच्यते इति वेदान्ते निर्णीतम्। एवं तत्र तत्तेजो असृजत, तत् सद्रूपं ब्रह्म तेजः असृजत। एवं तदपोसृजत, ता अन्नमसृजन्त इत्यादि वाक्यानि तत्र सन्ति। तत्र तेजः, आपः, अन्नम्, अन्नम् अर्थात् पृथिवी इत्यादिना तस्यैव परमात्मनः ईक्षणपूर्वकं तेजोबन्नसृष्टृत्वम्
तेजोबन्न इत्युक्तौ तेजः आपः अन्नं पृथिवी त्रयाणामेव भूतानां सृष्टिः तत्र उक्ता अभिधाय ततः परमपि श्रुतं तेषां खल्वेषां भूतानां त्रीण्येव बीजानि भवन्ति आण्डजं जीवजम् उद्भिज्यमिति इत्यादिना अंडजादि शरीर निर्मातृत्वञ्च सामगाः वर्णयन्ति इत्यर्थः। मूले इदमग्रे सदेवासीत् बहुत्वाय तदैक्षत तेजोवन्नाण्डजादीनि ससर्जेति च सामगाः। परमात्मा इदं सर्वं ससर्ज इति सामगा आहुः। सामगाः इति किमर्थम्? छान्दोग्योपनिषत् सामवेदीय, अतः ते छन्दोगाः सामगाः एवं वदन्ति। तेजोबन्नानि पृथिवी आपः तेजः इति भूतत्रयं सृजति परमात्मा। अनन्तरम् अन्ते इदं वाक्यम् उदाहृतं तेषां खल्वेषां भूतानां त्रीण्येव बीजानि भवन्ति आण्डजं जीवजम् उद्भिज्यमिति। यदिदं शरीरम् उत्पद्यमानं तत् चतुर्विधम् इति प्रसिद्धम्। कथं? जरायुजम् अंडजं जीवजम् उद्भिज्यमिति। किं नाम जरायुजं? तत्र वयमेव उदाहरणभूताः। जरायुभ्यो जातं गर्भाशयात् उत्पद्यमानं शरीरम् अस्मदादीनाम् इदं जरायुजम्। अनन्तरम् अंडजं तदेव आण्डजम्, अंडजमेव आण्डजम् इत्युच्यते। अंडाज्जायमानं पक्षिणां शरीरम् यथा। एवम् उद्भिज्यम्, उद्भिज्यम् इत्युक्तौ भूमिम् उद्भिद्य यद् जायते उत्पद्यते सस्यादिकम्। अनन्तरं स्वेदजं, स्वेदाज्जायमानं मशकादिकम्। यद्यपि श्रुतौ स्वेदजस्य पृथग्ग्रहणा नास्ति, तथापि उद्भिज्यमिति वर्तते खलु। तृतीयशब्दावरोधः संशोकजस्य इति सूत्रम्। तस्य अयमेव अर्थः यत् तृतीयं शरीरमुक्तं स्वेदजमिति, तेनैव उद्भिज्यमिति, तेनैव स्वेदजस्यापि ग्रहणं कृतम् इति। एवञ्च अंडजादि शरीरनिर्मातृत्वमपि तत्र उक्तम्। भूतानि सृजति ईश्वरः, तथैव सः भौतिकं शरीरमपि सृजति इति अयमपि अर्थः तत्र उक्तः। तत्र इत्युक्तौ छान्दोग्योपनिषदि उक्तः सामगाः एवम् आहुः। इदमग्र इति व्याख्यानं जातं। ततः परं मुण्डकोपनिषद्यपि इति मुण्डकोपनिषदि उक्तः अर्थः वर्ण्यमानः अस्ति। इमं भागं श्वः पश्यामः। अस्तु, इदानीं भवतां कालः। प्रश्नान् पृच्छन्तु। महोदय, अत्र मायामायिनम् इत्युक्ते पुनः उच्यतां, पूर्णतया उच्यताम्। अत्र माया इत्युक्ते मायिनम् इत्युक्ते माया यस्य वर्तते सः मायी, धनं यस्य वर्तते सः धनी इति खलु उच्यते। श्रूयते खलु? आमाम्। तद्वत् माया यस्य परमात्मनः वर्तते सः मायी। महोदय, ईश्वरस्य उपाधिः माया, जीवस्य अविद्या। तर्हि ईश्वरः इत्युक्ते ब्रह्मः वा न तस्य अधस्तन ब्रह्मस्य अधस्तनः देवता इत्युक्ते ईश्वरः इति व्यवह्रियते। एवमस्ति। ब्रह्मणः ब्रह्म इत्युक्तौ वेदान्तप्रतिपाद्यं ब्रह्म निर्गुणं, तस्यैव ब्रह्मणः सगुणं रूपम् ईश्वरः इत्युच्यते। सृष्टिकाले निर्गुणमपि ब्रह्म सगुणं भवति मायायोगात्। तस्मिन् सगुणे ब्रह्मणि ईश्वरशब्दः प्रयुज्यते। तत्र अपकृष्टम् अथवा निकृष्टं रूपमिति वक्तुं शक्यते, यतः
निरुपाधिकं तत् स्वस्वरूपेण स्थितम् इदानीं सोपाधिकं जातं खलु। निरुपाधिकं रूपमेव पारमार्थिकम्, इदानीम् अपारमार्थिकयोगोऽपि जातः। अतः आम् ब्रह्मापेक्षया ईश्वरः यद्यपि न अन्यः, किन्तु तस्यैव रूपान्तरम् कश्चन अपकर्षः वर्तते, तत् स्वीकुर्मः, यतः उपाधियोगः जातः। आम् देवता इति तु न वक्तव्यं, यतः यद्यपि इदानीं या छान्दोग्यश्रुतिरुदाहृता तत्र ब्रह्मण्यपि देवता शब्दः प्रयुक्तः, सेयं देवतैक्षत इति। किन्तु इदं क्वचित्कं भवति, देवता शब्दः इन्द्रादयः सन्ति खलु, इन्द्रः अग्निः वायुः इति, तत्र आधिक्येन देवता शब्दः प्रयुज्यते, तत्र ईश्वरशब्दः न प्रयुज्यते। आम् तदा उच्यते ब्रह्म इच्छति बहु एकं सद्विप्र बहुधा वदन्ति एवं तस्मात् ब्रह्म अस्माकं निर्माणं कृतवान् तर्हि इच्छा यदा आगतवान् तदा तत्तु ईश्वरस्य अर्थात् सगुणब्रह्मस्य आगतवान् न निर्गुणब्रह्मस्य ब्रह्मणः तत्र एवमस्ति, सगुणं ब्रह्म निर्गुणं ब्रह्म इति वस्तुद्वयं नास्ति। निर्गुणमेव ब्रह्म यदा गुणेन अथवा गुणैः सहितं तदा तदेव सगुणं भवति। अतः इच्छा यदा जायते तदा अवश्यं तद् ब्रह्म सगुणं भवति। इच्छा यतः केवले निष्क्रिये अस्थूलमननो इत्यादि रूपे ब्रह्मणि इच्छायाः असम्भवात् सगुणमेव ब्रह्म तत्, यत्र इच्छा उत्पद्यते, किन्तु तद् निर्गुणब्रह्मणो भिन्नमिति न मन्तव्यम्। अतः तस्यैव गुणयोगः जातः। इदानीं देवदत्तः केवलः आसीत् पूर्वं, स एव यदा दण्डं गृहीतवान् स एव दण्डी जातः। तदानीं दण्डविशिष्टः देवदत्तः अन्यः, दण्डरहितः अन्यः इति द्वौ देवदत्तौ न स्तः। एवं खलु? आम् तद्वदेव किन्तु ब्रह्म तु सर्वातीतः, तदा गुणः किं रूपेण तिष्ठति? ब्रह्म किमिति? ब्रह्म तु ब्रह्म गुणाति सर्वातीतः, तर्हि किं प्रकारेण गुणः आगच्छति? न ब्रह्म नाम निर्गुणे ब्रह्मणि गुणः कथम् आगच्छति इति वा? आम् तत्र इदमेव कारणं, मायाबिम्बो वशीकृत्य इति यदुक्तमादौ, मायोपाधिकं यदा भवति तदा निर्गुणेऽपि गुणाः आयान्ति। उपाधेः अयमेव विशेषः। उपाधिः किं करोति? स्वस्मिन् विद्यमानं धर्मम् अन्यस्मिन् खलु संक्रामयति उपाधिः। यथा जपाकुसुमं स्वस्मिन् विद्यमानं रक्तवर्णं स्फटिके आसञ्जयति, एवं खलु? अत एव स उपाधिः इत्युच्यते। एवमेव ब्रह्मणि गुणाभावेऽपि योऽयं ब्रह्मणः उपाधिः माया, तत्र तु गुणा अवश्यं सन्ति। तमो रजसत्त्वगुणा इति खलु उक्तम्? आम् तमो रजसत्त्वगुणा सा माया, अतः ब्रह्मणि गुणाः आयान्ति। अस्तु प्रश्नाः सन्ति वा? इदानीं नास्ति मन्ये। श्वः भानुवासरः, परश्वः पुनः मिलामः। अस्तु अस्तु। नमः श्रीशङ्कर। नमः श्रीशङ्करानन्द गुरुपादाम्बुजन्मने सविलासमहामोह ग्राहग्रासैककर्मणे। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्।
श्रीरामकृष्णार्पणमस्तु। नमो नमः महोदय। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूप